श्रीदशावतारस्तोत्रम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। देवो नः शुभमातनोतु दशधा निर्वर्तयन् भूमिकाम् रङ्गे धामनिलब्धनिर्भररसैरध्यक्षितो भावुकैः यद्भावेषु पृथग्विधेष्वनुगुणान् भावान् स्वयं बिभ्रति। यद्धर्मैरिह धर्मिणी विहरते नानाकृतिर्नायिका। देवो नः शुभमातनोतु दशधा निर्वर्तयन् भूमिकाम् रङ्गे धामनिलब्धनिर्भररसैरध्यक्षितो भावुकैः यद्भावेषु पृथग्विधेष्वनुगुणान् भावान् स्वयं बिभ्रति। यद्धर्मैरिह धर्मिणी विहरते नानाकृतिर्नायिका। निर्मग्नश्रुतिजालमार्गणदशा दत्तक्षणैर्वीक्षणैः अन्तस्तन्वदिवारविन्दगहनान्यौदन्वतीनामपाम् निष्प्रत्यूहत्तरङ्गरिङ्गणमिथः प्रत्यूढपाथश्छटा। डोलारोह सदोहळम् भगवतो मात्स्यम् वपुः पातु नः। अव्यासुर्भुवनत्रयीमनिभृतम् कण्डूयनैरद्रिणा। निद्राणस्य परस्य कूर्मवपुषो निःश्वासवातोर्मयः यद्विक्षेपणसंस्कृतो दधिपयः प्रेङ्खोलपर्यङ्किका। नित्यारोहणनिर्वृतो विहरते देवः सहैव श्रिया। गोपायेदनिशम् जगन्ति कुहना पोत्री पवित्रीकृत। ब्रह्माण्डः प्रलयोर्मिघोषगुरुभिर्घोणारवैर्घुर्घुरैः यद्दंष्ट्राङ्कुरकोटिगाढघटना निष्कम्पनित्यस्थितिः। ब्रह्मस्तम्भमसौ दसौ भगवती मुस्तेव विश्वम्भरा। प्रत्यादिष्टपुरातनप्रहरणग्रामः क्षणम् पाणिजैः अव्यात्रीणि जगन्त्यकुण्ठमहिमा वैकुण्ठकण्ठीरवः। यत्प्रादुर्भवनादवन्ध्यजठरा यादृच्छिकाद्वेदसाम् या काचित् सहसा महासुरग्रहस्थूणा पितामह्यभूत्। व्रीडाविद्दवदान्यदानवयशो नासीरधाटी भटः त्रय्यक्षम् मकुटम् पुनन्नवतु नस्त्रैविक्रमो विक्रमः। यत्प्रस्तावसमुच्छ्रितध्वजपटी वृत्तान्तसिद्धान्तिभिः स्रोतोभिः सुरसिन्धुरष्टसु दिशा सौधेषु दोधूयते। क्रोधाग्निम् जमदग्निपीडनभवम् सन्तर्पयिष्यन् क्रमात्। अक्षत्रामिह सन्ततक्षय इमाम् त्रिःसप्तकृत्वक्षितिम् दत्त्वा कर्मणि दक्षिणाम् क्वचन ताम् मास्कन्द्य सिन्धुम् वसन्। अब्रह्मण्यमपाकरोतु भगवानाब्रह्मकीटम् मुनिः। पारावारपयो विशोषणकला पारेणकालानल ज्वालाजालविहारहारिविशिखव्यापारघोरक्रमः। सर्वावस्थः सकृत्प्रपन्नजनता संरक्षणैकव्रती। धर्मो विग्रहवानधर्मविरतिम् धन्वी स तन्वीतनः। फक्कत्कौरवपट्टणप्रभृतयः प्रास्तप्रलम्बादयः।
तालाङ्कस्य तथा विधा विहृतयस्तन्वन्तु भद्राणि नः क्षीरम् शर्कर एव याभिरपृथग्भूताः प्रभूतैर्गुणैः आकौमारकमस्वदन्तजगते कृष्णस्य ताः केळयः नाथायैव नमः पदम् भवतु नश्चित्रैश्चरित्रक्रमैः भूयोभिर्भुवनान्यमूनिकुहना गोपाय गोपायते काळिन्दीरसिकाय काळ्यफणिस्फारस्फटावाटिका रङ्गोत्सङ्गविशङ्कचङ्क्रमधुरा पर्याय चर्यायते भाविन्या दशया भवन्निह भवध्वंसाय नः कल्पताम् कल्की विष्णुयशःसुतः कलिकथा कालुष्यकूलङ्कषः निःशेषक्षतकण्टके क्षितितले धाराजलौघैर्ध्रुवम् धर्मम् कार्तयुगम् प्ररोहयति यन्निस्त्रिंशधाराधरः इच्छामि न विहारकच्छपमहापोत्रिन्यदृच्छाहरे रक्षावामनरोषरामकरुणा काकुत्स्थहेलाहलिन् क्रीडावल्लवकल्कवाहनदशा कल्किन्नितिप्रत्यहम् जल्पन्तः पुरुषाः पुनन्ति भुवनम् पुण्यौघपण्यापणाः इच्छामि न विहारकच्छपमहापोत्रिन्यदृच्छाहरे रक्षावामनरोषरामकरुणा काकुत्स्थहेलाहलिन् क्रीडावल्लवकल्कवाहनदशा कल्किन्नितिप्रत्यहम् जल्पन्तः पुरुषाः पुनन्ति भुवनम् पुण्यौघपण्यापणाः विद्योदन्वतिवेङ्कटेश्वरकवौ जातम् जगन्मङ्गलम् देवेशस्य दशावतारविषयम् स्तोत्रम् विवक्षेतयः वक्त्रे तस्य सरस्वती बहुमुखी भक्तिः परामानसे शुद्धिः कापि तनौ दिशासु दशसु ख्यातिः शुभा जृम्भते विद्योदन्वतिवेङ्कटेश्वरकवौ जातम् जगन्मङ्गलम् देवेशस्य दशावतारविषयम् स्तोत्रम् विवक्षेतयः वक्त्रे तस्य सरस्वती बहुमुखी भक्तिः परामानसे शुद्धिः कापि तनौ दिशासु दशसु ख्यातिः शुभा जृम्भते कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।